आचार्य द्वितीय खंड साहित्य विभाग तृतीय प्रश्न पत्रे काव्य प्रकाश दोष प्रकरणम भागद्वयम। अहम डॉक्टर सीताराम शर्मा विभागाध्यक्ष साहित्य विभागस्य राजकीय धूलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर जयपुरम। अद्य दिनांक 20 अगस्त सप्तमोल्लासे वाक्य दोष विवेचनम। आचार्य मम्मटेन प्रथमोल्लासे काव्य प्रकाशे काव्य परिभाषा प्रतिपादिता यथा तद्दोषो शब्दार्थो सगुणावनलंकृति पुनः क्वापि, अर्थात अदोषौ सगुणौ शब्दार्थौ एव काव्यम पुनश्च काव्य से आत्मा रस है, अतएव आत्माया अपकर्षकः व आत्माया अपकारं कुर्वन् दोषः इत्युक्तं प्रकरणान्तरे सप्तमोल्लासे दोषाणां विशद विवेचनं प्रस्तुतं। तेन दोष विवेचन पूर्वमेव पदगत समासगतश्च दोषाणां स्वरूपं कथितं। साम्प्रतं वाक्य दोष स्वरूपम् अत्र विवेचनीयम्। आचार्य द्वितीय खंडस्य छात्राणां कृते पाठोऽयं मया प्रस्तूयते। ये दोषा नैका पदेषु वर्तन्ते। कश्चित् एकस्य पदे यदि दोषः वर्तते तर्हि पददोषः, किन्तु नैक पदेषु यदि दोषाः वर्तन्ते तर्हि वाक्यदोषाः, अर्थात पदानां समाहारः वाक्यम् इति अभिधीयते। अतः वाक्यदोषाः कुत्र भवन्ति? यत्र नैक पदेषु दोषाः वर्तन्ते, यतो हि पदानां समूहः वाक्यम् इति निगदितम्। आचार्येण कारिकासु 21 वाक्यदोषाः उच्यन्ते, यथा प्रतिकूलवर्णमुपहत लुप्तविसर्गं विसन्धिहतव्रतं न्यूनाधिककथितपदं तत्प्रकर्षं समाप्त पुनरात्तमम्। अर्थान्तरैकवाचकमभवन् मतयो गमनम् अभिहितवाच्यम् अपदस्थपदसमासं संकीर्णं गभितप्रसिद्धिहतं भग्नप्रक्रममक्रम ममतपरार्थं च वाक्यमेव तथा। अनेन प्रकारेण 21 प्रकाराः वाक्यदोषाः कविना कथितम्। क्रमानुसारेण प्रतिकूलवर्णता, उपहतविसर्गता, विसन्धि, हतव्रतता, न्यूनपदता, अधिकपदता, कथितपदता, पतत्प्रकर्षता, समाप्त पुनरात्तता, अर्थांतरिकवाचकता, अभवन मत संबंध है, अमत योग है, अनभिहित वाच्यता, स्थान पदता, स्थान समासता, संकीर्णता, गर्भितता, प्रसिद्ध विरोध है, भग्न प्रक्रमता, अक्रमता, अमतार्थता इत्यर्थ है इत्यादयः सोदाहरणेन विवेचनं कतिपय प्रसिद्ध वाक्यदोषाणां कृतमत्र। सर्वप्रथमं प्रतिकूलवर्णत्वं। प्रतिकूलवर्णानां प्रयोगं यत्र भवति शास्त्रमतानुसारं यस्मिन् रसे येषां वर्णानां प्रयोगं न विहितं तस्य विपरीतवर्णानां प्रयोगं यदा भवति तदा प्रतिकूलवर्णत्वदोषो वर्तते। वर्णानां रसगुणत्वम्, अर्थात कश्चित् रसस्य गुणत्वे कीदृशानां वर्णानां प्रयोगं भवेदिति अष्टमोल्लासे रसगुणत्व गुणप्रकरणे स्थापितं कविना। यथा श्रृंगारे श्रुतिकटुत्वेन टवर्गस्य प्रयोगं वर्जितं भवति, किंतु कश्चित् कविना यदि श्रृंगाररसे टवर्गस्य बाहुल्यं यदि क्रियते तदा दोषो वर्तते। अतः टवर्गस्य प्रयोगं यदि दृश्यते श्रृंगारे तर्हि दोषो। यथा अकुण्ठोत्कण्ठया पूर्णमाकण्ठं कलकण्ठिमां कम्बुकण्ठया क्षणं कण्ठे कुरुकण्ठार्तिमुद्धर। अत्र टवर्गस्य बाहुल्यं यद्यपि श्लोके श्रृंगाररसः वर्तते तथापि टवर्गस्य बाहुल्यम् अत्र
प्रतिकूलवर्णत्वदोषो वर्तते। अनेनैव उपहतविसर्गता द्वितीय यत्र विसर्गस्य ओत्वं वा लोपं भवेत् इति तत्र दोषोऽयं वर्तते। सर्वदा यदि ओत्वं विसर्गस्य क्रियते अथवा लोपं क्रियते तदा अयं दोषो सञ्जातः। यथा उदाहरणे धीरो विनीतो निपुणो वराकरो नृपोत्रस यस्य भृत्या बलोत्क्षिप्ता भवता बुद्धिप्रभाविता। पूर्वार्धे धीरो वीरो विनीतो निपुणो नृपो चतुर्षु पदेषु ओत्वं प्राप्यते। विसर्गस्य ओत्वम् इत्यर्थः। तथा उत्तरार्धे भृत्याः बलोत्क्षिप्ताः भक्ता त्रिषु पदेषु विसर्गलोपेन अत्र विसर्गानां लोपः। अतः दोषोऽयम् उपहत विसर्गता इति दोषः ज्ञायते। अनेनैव अपरे विसन्धि दोषः यत्र पदानां सन्धि भवितव्यः सन्धि आवश्यकी वर्तते किन्तु न भवेत् कविना नैव सन्धि क्रियते यदि तर्हि अत्र कारणत्रयं सन्धि न क्रियते तर्हि कारणत्रयं वक्ता नेच्छति। यदि वक्ताया इच्छा नास्ति सन्धि कर्तुं तर्हि कारणं शास्त्रनियमे अपि भेदद्वयं प्रगृह्यसंज्ञत्वेन विसर्गलोपत्वेन च इति शास्त्रनियमेन। यथा धीरोर्बले अतितते च अत्र संधि स्यात् किन्तु अनेनैव अतितते उचितानुवृत्ति अत्र संधि भवेत् किन्तु न कृत्ये। मध्ये संधि भवेत् किन्तु कविना नैव कृतम्। अतः अत्र विसन्धि दोषः। धीदोर्बले अतिते उचितानुवृत्ति आतन्वति विजय संपदमेत्य भातः इति श्लोके संध्याभाव है अर्थात संधि भवेत् किंतु न क्रियते। अनेनैव विसन्धि दोष है अश्लीलताजन्य है। तृतीय भेद है विसन्धि दोष है अश्लीलताजन्य है कष्टताजन्य है च पुनः भेदद्वयेन। यथा वेगादुड्डीय गगने चलंडामर चेष्टितः अयम उत्तपते पत्री ततोत्रेव रुचिं कुरुः। अत्र चलंडामर उत्तरार्धे चिंकु। अत्र रेखांक्ति पदेषु एतेषु पदेषु पुल्लिंग स्त्रीलिंगयो अधोभागस्य सूचकेन संध्यावश्लीलता वर्तते। संधि कारणेन अत्र अश्लीलत्वम् अतः संधि न क्रियते। अनेनैव ऊर्व्यासौ तरवाली मर्वन्ते पदेषु कष्टताजन्य संधि वर्तते। अनेन प्रकारेण विसन्धि दोषो अत्र भवति। हतवृत्तता अपर दोषः वर्तते। यदा लक्षणस्य अनुसरणेनापि श्रुति कर्णकटु गुरुभावं न प्राप्ते सति लक्षणस्य अनुसरणेन श्रुतिकर्णकटु गुरुभावं यदि न प्राप्यते तथापि अन्ते लघुरसस्य अननुरूप छंद प्रयोगं भवेदिति प्रकारत्रयम्। हतवृत्तता दोषो वर्तते। यथा उदाहरणे वदतु यन्निहान्यत स्वादु स्यात् प्रिया दशनात् छदात्। यदि हान्यस्तु स्वादु स्यात् इति अश्राव्यम्। अनेनैव विकसित सहकारिता हारि परिमल गुंजित पुंजित द्विरेफ। अत्र प्रथम पादे हारि पदे अप्राप्त गुरुभावांत लघु रूप हतवृत्तम्। हारि इति पदस्य अन्ते लघु रूप है हतवृत्तः। अत्र गुरुत्वस्य अभाव वर्तते। दृष्टे यत्र पतन्ति मूढमनसा वस्त्राणि वस्त्राणि च। अत्र वस्त्राणि च स्थाने यदि वस्त्राण्यपि भवेत् तर्हि तु चकारस्य स्थाने पकारो पदस्यान्ते गुरुताधिक्यं प्राप्तुं समर्थो। यतो हि वस्त्राणि च इति लघुरूपं चकारस्य किन्तु यस्मिन् स्थाने यदि वस्त्राण्यपि भवेत् तु चकारस्य स्थाने गुरुताम् आधिक्यं पकारः प्राप्तुं समर्थो। अतः
हतवर्तता दोषो वर्तते। अनेनैव न्यूनपदत्वं कश्चित् श्लोके यदि पदस्य न्यूनत्वम् अनुभूयते, पदस्य न्यूनत्वं, पदस्य आवश्यकता वर्तते किन्तु तस्य प्रयोगं न क्रियते, तदा दोषोऽयं ज्ञायते। यथा उदाहरणे तथा भूतं दृष्ट्वा नृपसदसि पाञ्चालतनया इति वेणीसंहारे एकस्मिन् पद्ये अत्र त्रिषु पदेषु कर्तारूपेण अस्माभिः इति पदस्य प्रयोगं भवेत् किन्तु कविना नैव कृतम्। अतः अस्माभिः पदस्य प्रयोगं नैव कृतं न्यूनत्वं। चतुर्थचरणे खिन्नपदपूर्वे अपि इत्थम् इति पदस्य प्रयोगं भवेत्। अर्थात चतुर्थचरणे खिन्ने इति पदः एकः, किन्तु तस्य पूर्वम् इत्थम् इति पदस्य प्रयोगं भवेत् किन्तु कविना नैव कृतम्। अतः न्यूनत्वं वर्तते, न्यूनत्वदोषः वर्तते। अनेनैव अधिकपदत्वं, कस्य पदस्य आवश्यकता नास्ति किन्तु तस्य प्रयोगं क्रियते, तत्र आधिक्यं वर्तते पदस्य आवश्यकतां विना, तर्हि अधिकपदत्वदोषः। अर्थात कारणं विना प्रयोगम् आधिक्यं भवति, तस्य कारणं नास्ति, प्रयोगस्य आवश्यकता नास्ति, तथापि तस्य पदस्य प्रयोगं यदि क्रियते कविना तर्हि अधिकपदत्वदोषो वर्तते। यथा उदाहरणे इदम् अनुचितं मक्रमश्च पुंसां यदि जरास्वविमानमथा विकाराः तदपि न च कृतं नितम्बनीनां स्तनपतनाद्वदि जीवितं रतं वा। अत्र तृतीयचरणे कृतं पदाधिक्यं, पूर्वार्धे मान्मथा विकारापदेन सह कृतापदस्य प्रयोगं न कृतम्। अत्र कृतापदस्य प्रयोगं करणीयं किन्तु न कृतम्। अनेनैव तत्तु जीवितं रतं पदेन सह कृतं पदप्रयोगं नोचितं। जीवितं रतं पदस्य प्रयोगम् अत्र कृतं पदस्य प्रयोगं, तर्हि आवश्यकता नास्ति, तर्हि नोचितम्। अतः अधिकपदत्वदोषः वर्तते। अनेनैव पतत्प्रकर्षः, यत्र उपरि श्लोकस्य त्रिचरणेषु उत्कर्षः भवेत्, पदस्य श्लोकस्य चरणेषु, किन्तु चतुर्थचरणे तस्य अपकर्षः यदि भवेत् तर्हि पतत्प्रकर्षः। श्लोकपूर्वार्धे वर्णरचनाधर्मेण यो नियमः प्राप्यते तस्य नियमस्य पालनं यदि उत्तरार्धे चतुर्थचरणे यदि नैव भवति, तस्य स्वरूपं नैव दृश्यते, हासः भवति, अपकर्षः भवति वा पतनं भवति, तदा पतत्प्रकर्षदोषः ज्ञायते। यथा उदाहरणे कैक कुत्र न घुरघुरायित धुरी घोरो घुरेत सूकरः कैकं कमलाकरं विकलं कर्तुं करीनोद्यतः के काति वनान्यरण्यमहिषा नोन्मूलये यूर्युतः सिंगी स्नेहविलासबद्धवसितं पंचानने वर्तते। अत्र त्रिषु पदेषु तु सिंगी स्नेहविलासबद्धवसितं पंचाननो वर्तते, अत्र पतत्प्रकर्षः। चतुर्थचरणे यादृशी वर्णरचना त्रिषु पदेषु तादृशी नैव दृष्टा, तत्र तु ओजरसः, ओजगुणः। अनेनैव चतुर्थचरणे वर्णानां संरचना यादृशी न आसीत्, तथापि त्रिषु चरणेषु उत्कृष्टरचना, अतः चतुर्थचरणे पतत्प्रकर्षदोषः वर्तते। अनेनैव समाप्तपुनरात्तत्वं कदा वर्तते? यदा कश्चित् पदविशेषस्य विशेषाणां वर्णनं समाप्य मुख्यवाक्यस्य समापनं कृत्वा एकवारं कवि स्ववाक्यस्य प्रयोगं कृत्वा समापनं करोति, पुनश्च अग्रिमचरणे एकस्य विशेषणस्य प्रयोगेन तस्य पुनः स्वरूपं पुनः प्रकाशनं करोति, तर्हि तस्य प्रतिपादनं दोषोऽयं ज्ञायते। यतोहि एकवारं यदि वाक्यस्य समापनं भवेत् तर्हि पुनः एकस्मिन् वाक्ये कश्चित् पदस्य विशेषणं कृत्वा तस्य प्रयोगं करोति, तदा समाप्तपुनरात्तं दोषः वर्तते। यथा
क्वाणः प्रेम तनोत वो नव वयोलास्याय वेणुस्वन। अत्र क्वाणः पदस्य विशेषाणां समापनेन पुनः नववयोलास्याय वेणुस्वन इति विशेषणं कथनेन समाप्त पुनरात् दोषो अनुभूयते। एकवारं विशेषणानां समापनं कृतं किन्तु पुनः नववयोलास्याय वेणुस्वन इति विशेषणस्य कथनं करोति, अतः दोषोऽयं वर्तते। अनेनैव वाच्यस्य न विधानं दोषो वर्तते। अग्रे कथं, यदा अवश्यमेव कथनीय शब्दस्य कथनं न क्रियते, यस्य कथनस्य आवश्यकता वर्तते तस्य कथनं तु न क्रियते, अर्थात कश्चित् पदस्य कथनं यद्यपि आवश्यकं तथापि तस्य स्थापनं न क्रियते, तदा दोषोऽयं विद्यते। यथा उदाहरणे अप्राकृतस्य चरितातिशयस्य दृष्टैस्तुद्भूतैरुपहतस्य तथापि नास्ता। अत्र तथापि पदस्य प्रयोगम् उत्तरवाक्ये सति प्रथम वाक्यस्य स्थिति भिन्ना भवेत्, अर्थात प्रथम वाक्यस्य स्थिति यदि भिन्ना भवेत् इति अपहृतस्य षष्ट्यन्तपदस्य स्थाने यदि अपहृतोऽस्मि पदप्रयोगं कर्तव्यं तर्हि शोभनं भवेत्। अस्याभावेन वाच्यास्थानाभिधान नाम्ना दोषो वर्तते। अनेनैव अग्रे संकीर्णता दोषः है। यदा एकस्य वाक्यस्य मेलनम् अपरे वाक्ये स्यादिति वाक्यांतरस्य पदानि वाक्यांतरम् अनुप्रविशन्ति, एकस्य वाक्यस्य प्रयोगं वा प्रवेशम् अपरे वाक्ये यदि भवति तर्हि संकीर्णता दोषो वर्तते। उदाहरणे किमिति न पश्यसि कोऽपि पादगतं बहुगुणं गृहाणेमं ननु मुञ्च हृदयनाथं कंठे मनस्तमोरूपम्। वाक्यांतरे पदानि परस्परम् अनुप्रविशन् दोषोऽयं लक्ष्यते। अनेनैव गर्भितता दोषः कदा भवति, यदा कश्चित् वाक्यस्य मध्ये गर्भवत् अपरवाक्यं प्रविशति, यथा गर्भे बालकः प्रविशति तथैव अपरवाक्यं तस्य प्रवेशं भवति कश्चित् वाक्यस्य मध्ये, तदा गर्भितता दोषो वर्तते। यथा परापकारनिरतैः दुर्जनैः सह संगति वदामि भवतस्तत्त्वं न विधेया कदाचन। अत्र तृतीय चरणे वाक्यांतर मध्ये प्रविष्ट है, अतएव अयं दोषः दृश्यते। अन्यश्च प्रसिद्ध विरुद्धता दोषः है। यदि कवि परंपरायां कतिपय विशिष्ट शब्दानां प्रयोगं वा प्रयोगस्य अर्थानां विशेष वर्णन रूपेण नियमः प्रचलति, कवि परंपरायां कवयः विशिष्ट रूपेण कश्चित् शब्दस्य प्रयोगं कुर्वन्ति, किन्तु एतादृशी कवि समय कवि परंपरा वा कवि प्रसिद्धि इति उच्यते। कवि भी परंपरायाः नियमानां च आचरणं कुर्वन्ति, कवि भी क्रियते, तदा प्रसिद्ध परंपरा कथ्यते। किंतु तस्या परंपरायाः यदि उल्लंघनं क्रियते, अतिक्रमः क्रियते वा, तदा प्रसिद्ध विरुद्धता दोषो वर्तते। यथा उदाहरणे मंजिरादि ऋणितप्रायं पक्षिषु पूजितं प्रभृतिं स्तनितमणितादिषु मेघादिषु गर्जिता प्रमुखम्। अत्र रवो मंडुकादिषु प्रसिद्धो वर्तते। रवो शब्दस्य प्रयोगं मंडुकादिषु प्रसिद्धो, न तो सिंहनादे, किंतु अत्र सिंहनादे यदि रवो शब्दस्य प्रयोगः यदि क्रियते तर्हि प्रसिद्ध विरुद्धता दोषो वर्तते। अनेनैव भग्न प्रक्रमता दोषः। यत्र प्रकरणस्य भंगत्वं प्राप्यते, प्रकरणस्य भंगत्वं, तदा दोषोऽयं भवेदिति। अर्थात प्रकरणे भग्नावस्था यदि प्राप्यते, यथा उदाहरणे नाथे निशाया नेते नियोगात् दस्तंगते हंत निशायापि याता। अत्र गता इति गम धातु प्रयोग प्रकरणे या धातुना याता पदस्य प्रयोगं प्रकृत्या भग्न प्रकृतां रूपेण दोषः ज्ञायते। अस्य स्थाने गता निशापि यदि कथनं भवेत् तर्हि उचितं भवेदिति। अनेन प्रकारेण प्रमुखः वाक्यदोषः विवेचिता मया।
धन्याः।